ओम धाता रातिर्धाता धाता रातिः सविता सविता रातिर्धाता धाता रातिः सविता सविता रातिः सवितेदमिदगुं सविता रातिः सवितेदं सवितेदमिदगुं सविता सवितेदं जुषन्तामिदगुं सविता सवितेदं जुषन्ताम् इदं जुषन्तामिदमिदं जुषन्तां प्रजापतिर्जुषन्तामिदमिदं जुषन्तां प्रजापतिः जुषन्तां प्रजापतिर्जुषन्तां प्रजापतिर्निधिपतिः जुषन्तां प्रजापतिर्निधिपतिः प्रजापतिर्निधिपतिर्नो निधिपतिः प्रजापतिर्निधिपतिर्नः प्रजापतिरिति प्रजापतिः निधिपतिर्नो निधिपतिर्नो अग्निरग्निर्नो निधिपतिर्नो अग्निः निधिपतिरिति निधिपतिः नो अग्निरग्निर्नो अग्निः अग्निरित्यग्निः त्वष्टा विष्णुर्विष्णस्त्वष्टा त्वष्टा विष्णुः प्रजया विष्णस्त्वष्टा त्वष्टा विष्णुः प्रजया प्रजया विष्णुर्विष्णुः प्रजया सगुम्रराणः प्रजया विष्णुर्विष्णुः प्रजया सगुम्रराणः प्रजया सगुम्रराणो यजमानाय सगुम्रराणः प्रजया सगुम्रराणो यजमानाय प्रजयेति प्रजया सगुम्रराणो यजमानाय सगुम्रराणो यजमानाय द्रविणं यजमानाय सगुम्रराणो यजमानाय द्रविणं सगुम्रराण इति संरराणः यजमानाय द्रविणं यजमानाय द्रविणं दधातु द्रविणं यजमानाय द्रविणं दधातु द्रविणं दधातु द्रविणं दधातु दधात्विति दधातु बह्वीर्भवन्तीरुपजायमानाः इह वैन्द्रो रमयतु गावः पूषास्था अयक्ष्माव प्रजया सगुं सृजामि रायस्पोषेण बहुला भवन्तीः ऊर्जं पयः पिन्वमाना घृतं च जीवो जीवन्तीरुपवस्पतेयं द्यौश्चेयं यज्ञं पृथिवी च सन्दुहाता धाता सोमेन सह वातेन वायुः यजमानाय द्रविणं दधातु हरिः। ॐ वृषशैलाधिप एव दैवतन्नः वृषभाद्रेश्वर एव दैवतन्नः फणिशैलाधिप एव दैवतन्नः भगवान् वेङ्कट एव दैवतन्नः श्रीनिवासः परदैवतन्नः श्रीनिवासः परमन्धनन्नः श्रीनिवासः कुलदैवतन्नः श्रीनिवासः परमागतिर्नः वक्राब्जे भाग्यलक्ष्मीः करतलकमले सर्वदा दानलक्ष्मीः दोर्दण्डे वीरलक्ष्मीः हृदयसरसिजे भूतकारुण्यलक्ष्मीः खड्गाग्रे शौर्यलक्ष्मीः निखिलगुणगणाडम्बरे कीर्तिलक्ष्मीः सर्वाङ्गे सौम्यलक्ष्मीः महितविजयतां सर्वसाम्राज्यलक्ष्मीः श्रीर्वर्चस्वमायुष्यमारोग्यमाविधाच्चोभमानं महीयसे धान्यं धनं पशुं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायुः श्रियः कान्ताय कल्याणनिधये निधयेऽर्थिनाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्। पृथिवी शान्ता साग्निना शान्ता सामे शान्ता शुलगोषमयतु अन्तरिक्षगो शान्तं दत्वायुना शान्तं तन्मे शान्तगोषुजगोषमयतु द्यौः शान्ता सादित्येन शान्ता सामे शान्ता शुचगोषमयतु पृथिवी शान्तिरन्तरिक्षगो शान्तिर्द्यौः शान्तिर्देव
शान्तिरन्तरिक्षः शान्तिरवान्तरदिशाः शान्तिरग्निः शान्तिर्वायुः शान्तिरादित्यः शान्तिश्चन्द्रमाः शान्तिर्नक्षत्राणि शान्तिरापः शान्तिरोषधयः शान्तिर्वनस्पतयः शान्तिर्गौः शान्तिरजा शान्तिरश्वः शान्तिः पुरुषः शान्तिर्ब्रह्म शान्तिर्ब्राह्मणः शान्तिः शान्तिरेव शान्तिः शान्तिर्मेऽस्तु शान्तिः तयाः गो शान्त्या सर्वशान्त्या मह्यं द्विपदे चतुष्पदे च शान्तिं करोमि शान्तिर्मेऽस्तु शान्तिः ॐ शान्तिः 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 कृष्णः करोति कल्याणं करोति कृष्णः करोति कल्याणं करोति कल्याणं करोति कल्याणं कंस कल्याणं करोति कल्याणं कंस कल्याणं कंस कल्याणं कंस कुञ्जल कंस कल्याणं कंस कुञ्जल कंस कुञ्जल केसरी कुञ्जल कंस कुञ्जल केसरी कालन्ती चल कालन्ती चल कल्लोल चल कालन्ती चल कल्लोल चल कल्लोल चल कल्लोल कोलाहल कल्लोल चल कल्लोहल कोलाहल कल्लोल कोलाहल कल्लोल कोलाहल कुतूहली कोलाहल कल्लोल कोलाहल कुतूहली कुतूहली ॐ